वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं वायुतुल्य पराक्रमम्
वायुतुल्यपराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं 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 वायुतुल्यपराक्रमम्
वायुतुल्यपराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं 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 वायुतुल्यपराक्रमम् मम
वायुतुल्यपराक्रमम् मम कार्यार्थमागच्छ प्रणमामि मुहुर्मुहुः ॐ हनुमन्तं महावीरं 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 वायुतुल्यपराक्रमम्